हरि ओम्। अद्य अस्माकं चर्चायाः विषयः आलोच्यविषयः पाणिनेः इदं सूत्रम्। अस्माकं यदा पाठः आरब्धः ततः प्रभृति अस्माभिः वस्तुतः न कस्यापि सूत्रस्य एतावता अध्ययनं कृतम्। इदमत्र ऐदं प्राथम्येन सूत्रम् आलोच्यते साक्षात्। इतः पूर्वम् अन्ये विषयाः आलोचिताः। इदमेकं सूत्रम्। तत्र सूत्रं यदा आयाति तदा सर्वप्रथमं आ, तस्य उच्चारणम् आदिरन्तेन सहेता इति अस्ति। सहिता सहेता एवमस्ति किल। सहेता। तर्हि किमिदम् आदिरन्तेन सहेता। तर्हि पदच्छेदः कर्तव्यः। आदिः अन्तेन सह हिता इति एवं यद् क्रियते पदच्छेदः। पदच्छेदः। पदच्छेदः कर्तव्यः अर्थात् सन्धिविच्छेदः। पदच्छेदः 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 पदार्थोक्तिः विग्रहो वाक्ययोजना इति एवं रूपेण पतञ्जलिना क्वचित् उक्तमस्ति। का व्याख्या इति चेत् पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना एवं रूपेण उक्तमस्ति। भवतु तद् अत्र अस्माकं पुस्तकेषु क्वचित् क्वचित् लिखितमस्ति। पदच्छेदः सर्वादौ पदच्छेदः क्रियते। तथापि पदच्छेदः प्रतिपदम् अर्थः इति अतिविस्तरेण व्याख्यानं सम्प्रति न करिष्यते। तात्पर्यम् उक्त्वा अग्रे गमिष्यामः। कुतः इति चेत् सर्वत्र येन रूपेण यया परिभाषया अथवा अन्यैः सूत्रैः अथवा नियमैः अर्थः निष्पाद्यते ते नियमाः ताः परिभाषाः एतावता प्रायः न पठिताः। तस्मात् अ, तासाम् अथवा तेषां व्यवहारः अत्र न करिष्यते। तस्मात् संक्षेपेण सम्प्रति अर्थकथनं भवेत्। तथापि अत्र किञ्चित् आलोचनीयम्। अस्मिन् सूत्रे आदिः अन्तेन सह इता इति अस्ति। अ, अनुवृत्तिः काचित् अस्ति। अनुवृत्तिः इत्यस्य अर्थः अस्माभिः पूर्वं दृष्टः। अनुवृत्ति इत्यस्य अर्थः उपरि उपरिष्टात् कानिचन पदानि आयान्ति। कानि आयान्ति इति तत्र अ, मुनिना पाणिनिमुनिना अपि स्वरितचिह्नं प्रश्लिष्य अथवा स्वरितचिह्नयोजनेन निर्दिष्टं भवति। उत्तरवर्तिभिः आचार्यैः व्याख्यानं कृतं। तद् व्याख्यानेनापि ज्ञातं भवति। अस्माभिः अधुना तत् निर्णयं नास्ति कस्य अनुवृत्तिः भवति कस्य न भवति किमर्थं भवति किं वा स्यात्। तद् यद् उक्तमस्ति तद् गृहीत्वा अग्रे गन्तव्यं भवति। तस्मात् अनुवृत्तिः। तर्हि अत्र एकं सूत्रम् अस्ति। स्वं रूपं शब्दस्या शब्दसंज्ञा तस्मात् स्वम् इति पदम् अनुवर्तते। स्वम् इति पदम् आदिः अन्तेन इता सह स्वम्। एवञ्च अष्टाध्याय्यां यत्र इदं सूत्रं पठितमस्ति तत् संज्ञा प्रकरणमस्ति। तत्र संज्ञा इति पदं क्वापि न लभ्यते परन्तु प्रकरणं संज्ञा प्रकरणमस्ति इति ज्ञायते। तस्मात् संज्ञा इत्यपि एकं पदम् अत्र अध्याहर्तुं शक्यम्। अयम् अध्याहारः वर्तते। संज्ञा इति पदम् अध्याहृतं कथम् आक्षेपात्। आक्षेपः कः कृतः इति चेत् तत्र संज्ञाप्रकरणमस्ति। तस्मात् इदम् अध्याहृतम् इति एवं रूपेण स्वं रूपं स्वं संज्ञा इति पदद्वयम् आगतम्। तत्र हम्म, क्षणं अधुना यथा अस्माभिः
पूर्वम् आलोचितं यदि स्मर्यते यत् अथवा अत्रापि एकम् उदाहरणं स्वीकुर्मः। अ, कश्चित् जनः वर्तते, तस्य सेवकाः सन्ति। सः एकं सेवकं वदति, सेवकाः सन्ति, प्रथमं वदति, त्वया जलम् आनेतव्यम्। अन्येभ्यः वदति, युष्माभिः फलानि, त्वया जलम् आनेतव्यं, युष्माभिः फलानि इति वाक्यद्वयम् उक्तम्। अधुना युष्माभिः फलानि अत्र किं कर्तव्यम्? तर्हि अस्य वाक्यस्य अर्थः कर्तव्यः चेत्, इदमेकं वाक्यमस्ति, अस्य अर्थः कर्तव्यः चेत् उपरिष्टात् उपरितनं यद् वाक्यमस्ति ततः पदम् आनेतव्यं स्यात्। किं पदम् आनेतव्यं, किं पदम् अधः आगच्छेत् तद् अस्ति आनेतव्यम् इति पदम् आ अत्र आगच्छेत्। कुतः वैजात्यं वर्तते। त्वया इत्यस्य सजातीयं पदम् अत्र युष्माभिः इति वर्तते, जलम् इत्यस्य सजातीयं पदं फलानि इति वर्तते, आनेतव्यम् इति पदमेव नास्ति, तस्मात् तद् अत्र अधः आनेतुं शक्यं भवतु, तद् आनीतं। तर्हि आनेतव्यम् इति, परन्तु तथापि समस्या अस्ति। युष्माभिः फलानि आनेतव्यम् इति अन्वयः न भवति किल। अत्र तव्यप्रत्ययः अस्ति, तव्यप्रत्ययान्तं पदं सदैव यत् कर्म तेन तेन साधर्म्यं लभते। साधर्म्यमिति विभक्तिः वचनं लिंगं च, तर्हि अत्र या विभक्तिः यद्वचनं यल्लिंगं तद् अत्र भवेत्। तस्मात् अत्र यदि तत्र उचितं परिवर्तनं कर्तव्यं, युष्माभिः फलानि आनेतव्यानि इति इति परिवर्तनं। तर्हि व्यवहारे, लौकिकव्यवहारे एवं रूपेण जनाः स्वतः एव पदानि आनयन्ति, पदानि अनुवर्तयन्ति, मध्ये मध्ये विभक्तिविपरिणामः, वचनविपरिणामः, लिङ्गविपरिणामः सोऽपि क्रियते। विभक्ति, लिङ्ग, वचन विपरिणामः एतेषां परिवर्तनमपि यथा संभवं क्रियते, यथावश्यकं प्रकरणवशात् प्रकरणबलात् क्रियते, यथा अस्माभिः अत्र कृतं तद्वत् एतत् परिवर्तनं भवति। अस्तु तावत्। तथैव अत्र स्वम् इति यत् पदम् आगतमस्ति तस्य किञ्चित् परिवर्तनं कर्तव्यं भवति, स्वस्य इति। स्वस्य तस्य कः लाभः स्यात् तत् अग्रे वयं पश्यामः। अधुना अत्र यानि पदानि आगतानि सन्ति ता सर्वाणि एकत्र आनयामः चेत् आदिः, अन्त्येन, इता सह, इता सह इति योजयामि। ततः परं स्वस्य, संज्ञा। सामान्यतः वाक्ये एकं क्रियापदं भवति चेदेव वाक्यं, तत्र एकः नियमः अस्ति, कदाचित् पठितं स्यात्। एक पतञ्जलिना एव उक्तमस्ति, एकतिङ् वाक्यं। वाक्यस्य लक्षणं किम् इति चेत् पदोच्चयः वाक्यम् इति विविधानि लक्षणानि तत्र विविधेषु शास्त्रेषु सन्ति, परन्तु व्याकरणे पतञ्जलिना उक्तम् एकतिङ् वाक्यम्। अर्थात् वाक्यं किम् इति चेत् यस्मिन् अन्ततः एकं तिङन्तं पदं स्यात् तर्हि तद्वाक्यं, तिङन्तं पदं नास्ति चेत् तद्वाक्यं न। तस्मात् जनाः किं कुर्वन्ति, तिङन्तं पदं यदि नास्ति चेत् वाक्यमेव न, तर्हि तिङन्तं पदं न लिखन्ति, किमपि एकं पदम् अध्याहार्यम् इति कुर्वन्ति। तर्हि तत् किम् अध्याहार्यं चेत्, सामान्यतः अध्याहार्यमिति एतत् कारणवशात् तत् आनीय स्थापनीयं, तत्र युक्तिः वर्तते। तर्हि सामान्यतः कानि पदानि आयान्ति, भवति अथवा अस्ति अथवा वर्तते, तव विद्यते, एतेषु किमपि एकम् आनेतुं शक्यं। सामान्यतः अस्तिर्भवन्ति परः इत्यादिकं वचनमस्ति पतञ्जलेः, तस्मात् अस्ति भवति इति सामान्यतः आनेतुं शक्यते। न केवलम् अस्ति भवति, तत्र अस्ति भवति इत्येतेषां
उचितं रूपं भवति भवतः भवन्ति अथवा एवं रूपेण कदाचित् लकारपरिवर्तनं तदपि सम्भवेत् यथा प्रसङ्गं यथा प्रकरणं तथा परिवर्तनं सम्भवति तर्हि अत्र एकम् ईदृशं किमपि एकं पदं योजनीयं भवति सर्वत्र सूत्रेषु एवं कर्तव्यं स्यात् भवति केचित् जनाः केचित् व्याख्याकर्तारः भवेत् इत्यपि कुर्वन्ति चिन्ता नास्ति तथापि सम्भवेत् तथा कापि समस्या नास्ति भवति भवेत् केचित् वदन्ति भवतु चिन्ता नास्ति इदमपि सम्भवति तस्मात् वयं भवति इति स्वीकुर्मः तदपि एवं तर्हि अधुना अस्माकम् अत्र स्वम् इत्यस्य विभक्तिपरिणामः जातः आदिः अन्तेन इता सह स्वस्य संज्ञा भवति इति एकं वाक्यं लब्धं वाक्ययोजना पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना इति व्याख्या का इति चेत् पदच्छेदः जातः पदच्छेद पदार्थोक्तिः अवशिष्टा अस्ति विग्रहः विग्रहात् तदा तदा समासस्य विग्रहः ततः परं वाक्ययोजना वाक्ययोजनायाः कृते परिभाषादीनां प्रयोगः आवश्यकः भवति अत्र तथा सम्प्रति चिन्ता नास्ति भवतु तर्हि आदिः अन्त्येन इता आदिः इति आदिः इति किमस्ति प्रथमान्तं पदम् आदिः प्रथमान्तम् अन्तेन अन्तेन इति किमिदम् इति अन्ते भवः अन्त्यः इति शब्दः आयाति तस्य तृतीया तृतीयैकवचनम् अथवा तृतीयायाः एकवचनम् इति एवम् अस्ति इति बोद्धुं शक्नुमः इता इति किमस्ति तर्हि इत् इति शब्दः अस्ति इत् अस्माभिः किञ्चित् आलोचितमस्ति इत् इति तस्य इतः परम् आलोचनं भविष्यति इत् इति विषये आलोचनं भविष्यति इत् इति तकारान्तः शब्दः संज्ञा वर्तते नाम वर्तते पूर्वपाठे एतस्य किञ्चित् आलोचना कृता अस्ति तर्हि इत् इति अयं मूलशब्दः तस्य तृतीया तृतीया एकवचनं भवति इता कथम् इति चेत् मरुत् शब्दः वर्तते तकारान्तः मरुत् शब्दः तस्य रूपाणि कुर्मः चेत् मरुत् मरुतौ मरुतः मरुतं मरुतौ मरुतः तृतीयायां मरुता इति रूपं भवति तृतीयायां मरुता एवं रूपं भवति तद्वदत्र इत् इत्यस्य तृतीया भवति इता इत् इति शब्दस्य तृतीया एकवचनम् इता अधुना सह इति यदस्ति तृतीया सहयोगे तृतीया तृतीया कुतः आगता इति चेत् सह इति अव्ययम् अस्ति तस्मात् वस्तुतः तत्र सहेता सह इति यद् अव्ययम् अस्ति तस्मात् अत्र तृतीया आगता सह इति अव्ययम् इति अस्य परिचयः देयः किल सह इति अव्ययम् अस्ति अन्तेन इता सह तर्हि एवञ्च स्वस्य इति षष्ठीविपरिणामः वर्तते स्वम् इति पदस्य स्वस्य इति विपरिणामः अस्ति इति वयम् अत्र सुष्ठु बोद्धुं शक्नुमः वर्धनम् अत्र इतः परं एतावज्जातम् अग्रे तर्हि पदच्छेदः पदार्थोक्तिः प्रतिपदं विभक्त्यादि निर्देशानन्तरं पदार्थोक्तिः अधुना अत्र आदिः इति प्रथमान्तम् अस्ति आदि इत्यस्य अर्थः आरम्भः इति सामान्यतः अर्थः भवति आरम्भः आदिः इति एकः अर्थः अथवा आदिस्थाने आरंभस्थानं यद् भवति आदिस्थाने भवः तत्र विद्यमानः आदिस्थाने विद्यमानः भवति आदिः यथा अत्र मार्गस्य आदिः वर्तते अर्थात् अत्र मार्गस्य आरम्भः वर्तते इति एवं वक्तुं शक्यते इति एकः अर्थः अपरः यथा छात्राणां पङ्क्तिः अस्ति तर्हि
पङ्क्तेः अत्र आदिः वर्तते, अर्थात् अस्मात् स्थानात् पङ्क्तेः आरम्भः अस्ति, परन्तु पङ्क्तौ यः प्रथमः वर्तते सः प्रथमः अपि आदिः इति वक्तुं शक्यं। तस्मात् तत्र स्थितः अपि आदिः भवति, तद्वत् अत्र आदिः प्रथमस्थाने स्थितः, आदिस्थाने स्थितः इत्यपि आदिः भवति। तर्हि पदार्थो किं तत् पदच्छेदः पदार्थोक्तिः इति एतावत्पर्यन्तम् आगतं, पदार्थोक्तिः। अत्र समासादिकं तथा नास्ति, तथापि अत्र तद्धितप्रत्ययान्तमासीत्, तस्य विग्रहः अपि उक्तः, तस्य विश्लेषणं जातम्, अन्यत् अधिकं तथा वक्तव्यं नास्ति। तस्मात् विग्रहो वाक्ययोजना कर्तव्या। तर्हि अत्र वाक्ययोजना इत्युक्ते यानि पदानि आगतानि तानि उचितक्रमेण योजयानि। एवञ्च यदि तथा किमपि आवश्यकं तत् तत्र, यथा आदिः, अन्त्येन अन्त्येन पिता सह स्वस्य च इति एकम् अध्याहार्यं भवति, तद् वयं पश्यामः कथं स्वस्य च संज्ञा भवति। एवं रूपेण अत्र भविष्यति, स्वस्य च संज्ञा भवति। अर्थः, अस्य अर्थः कः इति चेत् वस्तुतः प्रत्याहारनिर्माणार्थम् इदं सूत्रम् उक्तम् अस्ति। एतदर्थम् अस्माभिः माहेश्वरसूत्राणि अत्र आनीय स्थाप्यन्ते चेत् लाभो भवेत्। इदम् अस्माकं प्रकृतं स्थलम्। अत्र एतानि माहेश्वरसूत्राणि ऐ उण् ऋलृ एओम् ऐ औ च हयवर ढल् इति माहेश्वराणि सूत्राणि सन्ति, अस्माभिः पूर्वम् आलोचितम्। तत्र आदिः, तर्हि आदिः कः इति चेत् अहं वर्णसमुदायं बोधयितुम् इच्छामि। पूर्वम् उक्तमेव अस्ति, तत् संक्षेपेण किञ्चित् वदामि। अहम् उ इ ऋ लृ इति एवं समुदायं बोधयितुम् इच्छामि। तदा मया किं कर्तव्यं? पाणिनिना लब्धानि एतानि माहेश्वरसूत्राणि सन्ति, तेषु यः वर्णक्रमः वर्तते तेन अयं समुदायः योजनीयः। अ इ उ इ उ ऋ लृ इति एवं क्रमः अत्र अस्ति, तेन क्रमेण एते स्थापनीयाः, स्थापिताः। अत्र यः प्रथमः वर्णः अस्ति सः ग्राह्यः, सः वर्णः अत्र अस्ति। तर्हि अयं वस्तुतः अस्माकं मनसि स्थिते समुदाये प्रथमः वर्णः, अयम् आदिः, प्रथमः वर्णः आदिः। अयं यथा अत्र आदिः तथा अत्र अयम् आदिः इति बोद्धव्यम्। हा, अस्य आदित्वम् अत्र आरोप्यम् इति वक्तुं शक्यं। तर्हि अयम् आदिः, तस् अयम् आदिः अत्र यद् वाक्यं कृतम् अस्माभिः, आदिः अन्तेन सह एवं रूपेण उच्चारितः चेत् इति एवं रूपेण मध्ये योजयामः चेत् अर्थस्य अधुना स्पष्टता भवेत्। उच्चारितः चेत् तर्हि वयं भाषायाः लेखनम् इति पक्षः न भवति, भाषायाः उच्चारणमेव पक्षः भवति। तस्मात् अत्र उच्चारणविषये एव विवरणं भवति। अस्तु, तर्हि अत्र आदिः अयं भवति, इकारः आदिः स्थापितः। अस्माकं मनसि स्थितः यः समुदायः वर्तते तस्य यः अन्तिमः वर्णः लकारः अत्र अस्ति, सः अन्तिमः वर्णः, तस्य समीपे अनन्तरं यः इत्संज्ञकवर्णः अस्ति। अस्माभिः इतः पूर्वं ज्ञातं यत् एतेषां सूत्राणाम् अन्तिमवर्णाः इत्संज्ञकाः सन्ति। तस्मात् अयम् अत्र इत्संज्ञकः क वर्णः अस्ति। तर्हि अयम् आदिः अन्तेन इता सह, इकारः आदिः, ककारश्च अन्तिमः अन्त्यः इत्। तर्हि तेन सह अयम् आदिः अन्तेन इता सह, अन्तिमेन इत् वर्णेन सह उच्चारितः। तर्हि अस्माभिः अत्र इक् इति उच्चारितम्, उच्चारणं कृतं, लिखितमपि उच्चारितमपि इक् इति।
तर्हि आदिः अन्तेन इता सह उच्चारितः चेत् किं भवति इति अग्रे उच्चारितः चेत् अधुना सामान्यतः वयम् एकं लौकिकम् उदाहरणं स्वीकुर्मः। यथा क्वचित् प्रदीर्घम् एकम् आसनम् एकं वस्त्रं वा प्रसारितमस्ति, विस्तीर्णमस्ति। तत्र विविधानि धान्यानि स्थापितानि सन्ति। एकः जनः आगत्य तद्वस्त्रस्य एकं प्रान्तं गृह्णाति, एकं प्रदेशम् अन्तिम यतः आगतः तत्र यत् प्रथमम् आदिः तत् सभागः तेन गृहीतः। अपरेण जनेन यः अपरस्यां दिशि भागः आसीत् सः गृहीतः, तैः उत्तोलनं कृतम्। तर्हि आदिः अन्त्यः तयोः उत्तोलनं कृतं चेत् तेन किं भवति, तत्र स्थितानि यानि धान्यानि सर्वाणि सर्वाणि अपि गृहीतानि भवन्ति। तद्वत् अत्र आदिः अन्तेन सह उच्चारितः चेत् किं भवति, ये मध्यगाः सन्ति, मध्ये मध्ये गच्छन्ति ते मध्यगाः, अथवा मध्ये भवाः मध्ये तिष्ठन्ति ते मध्यगाः। मध्यगाः ये मध्यगाः भवन्ति तेषां मध्यगानां ग्रहणं करोति, ग्रहणं करोति। तर्हि आदिः अन्तेन इता सह उच्चारितः चेत् सः किं करोति, मध्यगानां ग्रहणं करोति। अत्र प्रकरणं यदस्ति तेन किं भवेत्, मध्यगानां बोधं कारयति अथवा संज्ञां संज्ञां करोति, संज्ञां करोति अथवा संज्ञकः भवति, संज्ञकः भवति इति अत्र सामान्यतः व्याख्यायां लिखितं स्यात्। आदिः अन्तेन इता सह उच्चारितः चेत् मध्यगानां बोधं कारयति। कः कारयति अथवा कः करोति, तर्हि तस्मिन् वाक्ये किमस्ति, अस्माकं वाक्ये किमस्ति, आदिः अन्तेन इता सह इति अस्माकम् इदं वाक्यमस्ति। भवतु अत्र किञ्चित् अत्र एवं गृह्यते, आदिः अन्तेन इतः सह। तर्हि करोति इति ते अस्य अन्वयः केन स्यात्, आदिः इत्यनेन। आदिः यदि अन्तेन इता सह उच्चारितः तर्हि सः आदिः एतत् कार्यं करोति, ग्रहणं करोति, बोधं कारयति अथवा संज्ञां करोति अथवा संज्ञकः भवति। तर्हि कः संज्ञकः भवति चेत् आदिः स्वयमेव संज्ञकः भवति। आदिः एव संज्ञकः भवति। कस्य संज्ञकः भवति, मध्यगानां संज्ञकः भवति इति एकम् आगतं। तर्हि आदिः अस्ति अत्र संज्ञा, आदिः भवति संज्ञा। संगिनः के इति चेत् मध्यगाः, मध्ये के सन्ति भोः, अयम् आदिः अत्र वर्तते, मध्ये के सन्ति, उ ऋ लृ इति इत्संज्ञकानां ग्रहणं न कर्तव्यं। तर्हि इ इत्यस्मात् परम् उ ऋ लृ इति त्रयः सन्ति। तर्हि अयम् आदिः संज्ञा अस्ति। संगिनः के इति अस्माभिः, संगिनः के इति चेत् उ ऋ लृ इति एते संज्ञिनः सन्ति। एतावदागतम्। आदिः संज्ञकः अस्ति, आदिः संज्ञा अस्ति। संज्ञिनः के इति चेत् संज्ञिनः उ ऋ लृ इति सन्ति। परन्तु अभिष्टः समुदायस्तु इ उ ऋ लृ आसीत्। तर्हि अस्य किं कर्तव्यं, तर्हि अयम् आदिः किं करोति, एतदर्थमेव इदं पदम् आनीतं। किं, स्वस्य, स्वमिति पदम् आनीतं, तस्य विपरिणामः कृतः स्वस्य। तर्हि अत्र लेखनकाले मया यदुक्तं यत् आदिः अन्तेन इता सह उच्चारितः चेत् मध्यगानाम्, अत्र पुनः तत् आक्षेपवशात् यथा अस्माभिः आलोचितं तत् आक्षेपवशात् किं कर्तव्यं,
मध्यगानाम् इति कर्तव्यं तद्वाक्यम् अहं पुनः अत्र अधः आनयामि। आदिः अन्त्येन सह उच्चारितः चेत् अस्माभिः आलोचितं मध्यगानामपि भवति, तर्हि वयम् अत्र मध्यगानां संज्ञा भवति इदं स्वस्य च इति स्वस्य च इति विषये अधुना चिन्तनं मास्तु, तत् किञ्चित् भवतु, तत्रैव गन्तव्यमस्ति। तर्हि किम् आगतम्? आदिः संज्ञा भवति, आदिः संज्ञा अस्ति कस्य केषां चेत् मध्यगानां, परन्तु स्वस्य इति पदमस्ति तेन किं लभ्यते? अयम् आदिः यथा मध्यगानां संज्ञा भवति तद्वत् स्वस्य अपि संज्ञा भवति। यदि अयं स्वस्य अपि संज्ञा स्यात् तर्हि किम् आयातम् इति चेत् ये एते संज्ञिनः सन्ति तत्र इकारः अपि अस्ति इति बोद्धव्यम्। तर्हि आदिः अस्ति संज्ञा, संज्ञिनः सन्ति इ उ ऋ ल, एते सन्ति मध्यगाः, अयमस्ति सः स्वयं। तर्हि आदिः अन्तेन सह उच्चारितः चेत् मध्यगानां स्वस्य च संज्ञा भवति इति अस्माभिः अत्र लभ्यते। एतावत्पर्यन्तम् एवं रूपेण सूत्रस्य अर्थः जातः। आदिपदम् उच्चारितम्, अन्त्य अन्त्य इति पदम् उच्चारितं, तर्हि एतत् पदद्वयबलात् किं बोध्यते इति चेत् मध्यगानां ग्रहणं भवतु इति तत् पदोच्चारणबलात् बोधः जायते। एवं रूपेण अत्र इदं बोद्धव्यं। तर्हि अधुना अधुना अत्र अस्माभिः किं लब्धम् इति चेत् अन्तेन इता सह उच्चारितः आदिः उच्यताम्। का समस्या? तत्र केवलम् आदिः एव संज्ञा भवति वा? आदिः सत्यं तत्र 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 आदिः अस्माकम् अन्त्येन अस्माकं सह उ- संज्ञा भवति। आदिः संज्ञा अस्ति, परन्तु स एकाकी न संज्ञा, सः अन्तेन इता सह उच्चारितः चेत् एव संज्ञा। यथा कश्चित् जनः वर्तते, सः अधिकारी अस्ति, उच्च पदाधिकारी वर्तते सेनायां। सः यदा तस्य यत् स्थानमस्ति, अधिकारपदमस्ति, तद अनुकूलं वस्त्रं परिधत्ते, तदा सः बोधयति, तदा तं दृष्ट्वा जनाः अवगच्छन्ति अयम् अधिकारी। केवलं साधारणं वस्त्रं परिधाय आगच्छति चेत् जनाः न जानीयुः, बोद्धुं न शक्नुयुः अयम् अधिकारी अस्ति न वा। यदि पूर्वतः जानन्ति चेत् भिन्ना कथा, परन्तु नूतनः जनः नावगच्छेत्। परन्तु स जनः तादृशं वस्त्रं परिधाय आगच्छति चेत् जनाः दृष्ट्वैव अवगन्तुं शक्नुवन्ति अयम् अधिकारी। तर्हि तेन वस्त्रेण सह स जनः संज्ञा भवति, बोधकः भवति। वस्त्रं नास्ति चेत् न भवति। तद्वदत्र केवलम् इकारः न बोधकः, सः यदि अन्त्येन इता सह उच्चारितः तदा बोधकः इति अवगन्तव्यं। परन्तु इक् इति न संज्ञा, अन्त्येन इता सह आदिः एव संज्ञा, परन्तु सामान्यतः व्यवहारे अग्रे किम् इक् इति संज्ञा इति व्यवहारः अग्रे क्रियते। परन्तु व्याख्यायां कः संज्ञकः इति चेत् आदिरेव संज्ञकः, परन्तु आदि एकाकी न संज्ञकः, आदि एकाकी न संज्ञा। तर्हि सः अन्तेन इता सह अस्ति चेदेव तस्य तत् सामर्थ्यं। तथापि सामर्थ्यं ककारस्य नास्ति, ककारस्य सामर्थ्यं तु आदेः एव वर्तते, इकारस्यैव वर्तते इति अत्र तस्मात् तद्वाक्यमपि सूत्रस्य सूत्रस्य अधः यः अर्थः लिखितः भवति, यथा इदम् अस्माकं सूत्रं, तत्र अधः अत्र अधुना बहु दूरं गतः सः अर्थः भवतु। अयं सूत्रार्थः भवति। सामान्यतः अयं यः सूत्रार्थः भवति सः वृत्तिः इति उच्यते। वृत्तिः इति, वृत्तिः इत्यस्य अर्थः विवरणवाक्यम्, अर्थस्पष्टीकरणार्थं लिखितं वाक्यम् एव वृत्तिः। व्याकरणे का वृत्तिः चेत् सर्वाणि पदानि यानि सूत्रे उच्चारितानि सन्ति तानि, एवञ्च अनुवृत्त्यादिना आक्षेपेण परिभाषया विविधैः प्रकारैः यानि पदानि आयान्ति तानि सर्वाणि आनीतानि
ततः परं तेषु यः अन्वयः भवति तस्यापि विचारः कृतः। तदनन्तरं यः अर्थः जायते सः उक्तः चेत् वृत्तिः इति कथ्यते इति सामान्यतः अत्र व्याकरणे वृत्तिपदस्य अर्थः वर्तते। तर्हि सूत्रार्थः वा उच्यतां वृत्तिः वा उच्यतां चिन्ता नास्ति। तर्हि वृत्तौ किं लिखितमस्ति? अन्तेन इता सह आदिः मध्यगानां स्वस्य च संज्ञा भवति इति लिखितमस्ति। वयमिदं जानीमः, एवं लिखितमस्ति। तर्हि भवति इति क्रियापदमस्ति। अस्य कर्ता कः? अन्त्येन इता इति कर्ता अस्ति वा? सः इति कर्ता अस्ति वा? मध्यगानां कर्ता अस्ति वा? कर्तृबोधकम् अस्ति वा? स्वस्य इति कर्ता अस्ति वा? किमस्ति कर्त्या? कः अस्ति? संज्ञा इति वक्तुं शक्यते। संज्ञा भवति, परन्तु संज्ञा इति विधेयमस्ति। किम् उद्दिश्य इदं विहितम्? अयं यः आदिः भवति सः आदिः संज्ञा भवति। तस्मात् आदिः इदम् उद्देश्यमस्ति, आदि इदं विधेयमस्ति। तर्हि आदिः भवति। आदिः किं भवति? आदिः संज्ञा भवति। तस्मात् अत्र तर्हि कः संज्ञा इति चेत् आदिः एव संज्ञा, परन्तु एकाकी न अन्तेन इतासः इत्येव वाक्यस्यापि अर्थः अस्ति। सूत्रेपि आदिः अन्तेनेता आदिरन्तेन सहेता, तर्हि तत्रापि आदिः इत्येव प्रथमान्तमस्ति। अन्तेनेता इति तृतीयान्तमस्ति। तस्य तत्र संज्ञकत्वेन ग्रहणं नास्ति, सहायकत्वेन ग्रहणमस्ति, संज्ञकत्वेन नास्ति। गौणमस्ति, मुख्यं तु आदिः एव भवतु इति एवं रूपेण अस्य सूत्रस्य अर्थः सम्पन्नः। एतद्विषये यदि कश्चित् प्रश्नः स्यात् प्रष्टुं शक्यते। अन्यथा एतस्य किं तत् आदिः अन्तेन इतः सह अस्माभिः स्थापितः उदाहरणमपि दृष्टम्। इतोपि यदि उदाहरणानि द्रष्टव्यानि तर्हि यः अयम् आदिः वर्तते अन्तेन इतः सह अनेन लकारेण उच्चार्यते चेत् अल् इति लभ्यते। अल् इति लभ्यते। तर्हि अल् इत्यनेन सर्वे वर्णाः गृह्यन्ते। अल् इति प्रत्याहारे अयं यः अन्तेन इतः सह उच्चारितः आदिः प्रत्याहारः इति उच्यते। अस्य किं नाम भवति? प्रत्याहारः इति तस्य नाम। संक्षेपः अल्। अयम् अल् कान् बोधयति? सर्वान् वर्णान् बोधयति। तस्मात् अल् इत्यस्य अर्थः सर्वे वर्णाः। हल् इत्यस्य अर्थः सर्वाणि व्यञ्जनानि इति। अच् इत्यस्य अर्थः कः इति चेत् सर्वे स्वराः इति लभ्यते। तर्हि अल् हल् अच् इति एवं रूपेण प्रत्याहाराः सम्भवन्ति। अत्र केवलम् आदिरन्तेन सहिता इति केवलं माहेश्वरसूत्रेषु एव तस्य प्रवेशः अस्ति, कार्यक्षेत्रमस्ति, अन्यत्र नास्ति इति न। अन्यत्रापि बहुत्र वर्तते। तत् पाणिनेः एकं सूत्रमस्ति, तिप्तस् झि सिप्तस्तमिभ्वसोस् मध्ये एवमस्ति, अन्ते अस्ति ध्वमिड् वहि महिङ् इति एकम् अन्ते एकम् अस्ति। तत् दीर्घं सूत्रं, तत्र नैके प्रत्ययः उक्तः। तर्हि अत्र प्रथमः आदिः गृह्यते ति। सर्वदैव आदिः इत्यनेन आदिवर्णः एव इति न, अत्र ति गृहीतः इत्यपि बोद्धव्यम्। एवञ्च ङकारः गृह्यते, द्वयोः मेलनं क्रियते चेत् तिङ् इति पदम् आयाति। वयमिदं जानीमः, तिङ् सुप्तिङन्तं पदं। तर्हि तिङ् इत्यस्य अर्थः तिप् तस् झि सिप् तस्थ मिब् वस्मस् था त आतां झ थास् आतां ध्वम् ईट् वहि महिङ् इति अष्टादश प्रत्ययाः मध्ये 17 प्रत्ययाः मध्ये सन्ति। तिप् इति स्वयं च स्वस्यापि बोधकः भवति। तस्मात् अष्टादशानां प्रत्ययानां तिङ् इति संज्ञा भवति, अथवा ति इति संज्ञा भवति अन्तेन इतः सह उच्चारितः। तस्मात् अत्र आदिः इति पदेन सर्वदैव आदिवर्णः एव गृह्यते इति न। कदाचित् आदिसमुदायः, आदिप्रत्ययः, आदिपदम् इत्यपि ग्रहीतुं शक्यते, गृहीतं भवेत्। तस्मात् एवं रूपेण आदिः अन्तेन इतः सह उच्चारितः चेत् मध्यगानां स्वस्य च। अधुना तत् चकारस्य आनयनं किमर्थं कृतम् इति प्रश्नः
कदाचित् भवेत् तर्हि सः मध्यगानां संज्ञा भवति, स्वस्य च संज्ञा भवति इति द्वयम् अस्ति किल, स्वस्य अपि संज्ञा भवति, तस्मात् चकारस्य योजनम् अत्र कर्तव्यम् अभीष्टम्। एवं कश्चित् प्रश्नोऽस्ति चेदुच्यताम्। अन्यथा अन्तेनेत आदिरन्तेन सहिता इति सूत्रस्य आलोचना समाप्तिं गता इति वक्तुं शक्नुमः। तत्र तु कोऽपि प्रश्नः नास्ति, किन्तु तत्र अनुवृत्तिः कस्य अनुवृत्तिः भवति इति चेत् तत्र विभक्ति तत्र परिवर्तनं कुत्र कुत्र भवति तर्हि विभक्ति अग्रिमम् लिङ्। अस्माकम् अग्रिमं यद् व्याख्यानमस्ति अथवा अग्रिमः यः पाठः वर्तते तत्र अनुवृत्तिविषये किञ्चित् विस्तरः भविष्यति। तत्र अनुवृत्तिः कथं भवति, कियत् दूरं गच्छति, किं तत् चित्रम् इति विषये किञ्चित् आलोचना अस्ति। तस्मात् तदुत्तरम् अयं प्रश्नः कृतः चेत् वरम्। एवं अन्यत् किमपि न नास्ति। समयः अपि तर्हि गतः। तर्हि विरामं कुर्मः। ओम्।